तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्। जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः। तव त्रस्तं पादात् किसलयम् अरण्यांतरम् is a compound word. किसलयमरण्यांतरम् अगात् अरण्यांतरमगात् परं रेखारूपम् is a compound word. खास महाप्राणः। कमलम् अमुं कमलममुम् एव अमुमेव आश्रितं कमलममुमेवाश्रितं because of sandhi. अभूत् आश्रितमभूत् भास महाप्राणः। कमलममुमेवाश्रितमभूत्। तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्। जितानां कामाक्षि जितानां कामाक्षि because of sandhi anuswara changes to nga there. द्वितयम् अपि द्वितयमपि युक्तं परिभवे भास महाप्राणः। विदेशे वासः becomes Vaso because of sandhi. Va शरणगमनम् is a compound word. Va शरणगमनं va because of sandhi anuswara changes to the nasal of va. निजरिपोः is a compound word. जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः। तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्। जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः। गृहीत्वा याथार्थ्यन्निगमवचसां देशिककृपाकटाक्षार्कज्योतिःशमितममता बन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः। गृहीत्वा याथार्थ्यं बोत्थास महाप्राणः। निगमवचसां is a compound word. याथार्थ्यं निगमवचसां because of sandhi anuswara changes to न there. देशिककृपाकटाक्षार्कज्योतिः is a compound word. निगमवचसां देशिककृपाकटाक्षार्कज्योतिः because of sandhi anuswara changes to न there. न विसर्ग changes to sh. शमितममताबन्धतमसः is a compound word. धास महाप्राणः। So देशिककृपाकटाक्षार्कज्योतिःशमितममताबन्धतमसः because of sandhi. गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपाकटाक्षार्कज्योतिःशमितममताबन्धतमसः यतन्ते कामाक्षि is short there. प्रतिदिवसम् अन्तर्द्रढयितुम् is a compound word. ढास महाप्राणः। प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जम् is a compound word. सुकृतपरिपाकेन is a compound word. सुजनाः is a compound word. यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः। गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपाकटाक्षार्कज्योतिःशमितममताबन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः।